माय माऊली नमस्कार. त्रिवेणी ओवी जागर. श्रीमद भगवद्गीता चक्रीय पारायणात आज गीतेचा 18वा अध्याय मोक्ष संन्यास योग श्रवण करूया. ओम श्री परमात्मने नमः. अथ अष्टदशोऽध्यायः मोक्ष संन्यास योगः. अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशि निषूदन. श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः. त्याज्यं दोषवदितेके कर्म प्राहुर्मनीषिणाः. यज्ञदानतपः कर्म न त्याज्यमिति चापरे. निश्चैतं शृणु मे तत्र त्यागे भरतसत्तम. त्यागो हि पुरुषः व्याघ्रः त्रिविधः सम्प्रकीर्तिताः. यज्ञदानतपःकर्म न त्याज्यं कार्यमेव तत्. यज्ञो दानं तपश्चैव पावनानि मनीषिणाम्. एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानिति मे पार्थ निश्चितं मतमुत्तमम्. नियतस्य तु संन्यासः कर्मणो नोपपद्यते. मोहस्तस्य परित्यागस्तामस परिकीर्तितः. दुःखमित्येव यत्कर्म कायक्लेश भयात् त्यजेत्. स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्. कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन. सङ्गं त्यक्त्वा फलं चैव स त्याग सात्विको मताः. न द्वेष्टः अकुशलं कर्म कुशले नानुसज्जति. त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः. न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः. यस्तु कर्मफलत्यागी स त्यागी त्याभिधीयते. अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणा फलं. भवत्ते त्यागिनां प्रत्य न तु संन्यासिनां क्वचित्. पश्यतानि महाबाहो कारणानि निबोध मे. सांगे कृतान्ते प्रोक्तानि सिद्धे सर्वकर्मणाम्. अधिष्ठानं तथा कर्ता करणञ्च पृथक्विधं. विदिताच्च पृथक् चष्टा दैवं चैवात्र पञ्चमम्. शरीरं मनोर्भिर्यत् कर्म पारभते नराः. न्यायं वा विपरीतं वा पच्यन्ते तस्य हेतवाः. तत्रैवं सति कर्तारं आत्मानं केवलं तु यः पश्यन्त्य कृतबुद्धित्वान् न स पश्याति दुर्मतिः. यस्य नाहङ्कृतो भावो बुद्धिरो यस्य न लिप्यते. हत्वापि स इमान् लोकान् न हन्ति न निबन्धते. ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदनः. करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः. ज्ञानं कर्म च कर्ता च त्रिदैव गुणभेदतः. प्रोच्यते गुणसंज्ञाने संख्याने यथा वच्छृणुतान्यपि. सर्वभूतेषु येनैकं भावमव्ययमीक्षते. अविभक्तं विभक्तेषु तज्ज्ञानं विद्विसात्विकम्. पृथक्
पृथक्त्वेन तु यज्ञानं नानाभावन् पृथक् विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्विराजसं यत्तु कृष्णवदेकस्मिन् कार्यसक्तमहेतुकम् अतत्त्वार्थ अतल्पच तत तामसमुदाहुदम् नियतं सङ्गरहित मरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यतत् सात्विकमुच्यते यत्तु कामेप्सुनः कर्म साङ्गकारेण वः पुनः क्रियते बहुलायासं तद राजसमुदाहृदम् अनुबन्धं क्षयं हिंसा मनवेक्ष च पौरुषणं मोहादारभ्यते कर्म एतत्तामसमुच्यते मुक्तसङ्गो नहं वादी धृत्यु उत्साहसमन्विताः सिद्धय सिद्धधोरनिर्विकार कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सुर्लुब्धो युसात्मको शुचिः हर्षशोकान्वितः कर्ता राजस परिकीर्तिता अयुक्तः प्राकृतः स्तब्ध षडो नैष्कृतिको विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं धृतेश्चैव गुणतस त्रिविधं शृणुः प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्यभयाभये बन्धं मोक्षं च या वेत्ति बुद्धि सा पार्थ सात्विकी यया धर्ममधर्मश्च कार्यं चाकार्यमेव च अयथाव्रत प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मधर्ममिति या मन्यते तमसारुताः सर्वार्थान् विपरीताच्च च बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेन व्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुच्यति दुर्मेधा धृतिः सा पार्थ तामसी सुखं त्विदानि त्रिविधं शृणु मे भरतर्षभ यतदग्रे विषमेव परिणामे मृतोपमम् तत्सुखं सात्विकं प्रोक्तमात्मबुद्धिप्रसादजं विषय इन्द्रियसंयोगाद् यदग्रे मृतमोपमः परिणामे विषमिव तत्सुखं राजसंस्मृतं यदग्रे चानुबन्धे च शोकं मोहनमात्मना निद्रालस्य प्रमाद तत्तं तत्तामस मुदाहृदं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं ये देवी शातत्रिभिर्गुणैः ब्राह्मण क्षत्रिय विशां शूद्राणां च परं तपः कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणैः शमो दमसः तपः शौचं शान्तिर्राजवमेव च ज्ञानं विज्ञानमस्तित्वं ब्रह्मकर्म स्वभावजं शौर्यतेजो धृतिर्दाक्ष्यं योद्धे चाप्यपलायनं दानमीश्वरभावच्च क्षात्रं कर्म स्वभावजं कृषिगौरक्षवाणिज्यं
वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धि यदा वेदन्ति तच्छृणु यत प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमच्चर्य सिद्धिं विन्दति मानवो स्त्रियान् स्वधर्मविगुणाः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषं सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेन अग्निरिवारुताः असक्तबुद्धि सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्यसिद्धिं परमां सन्न्यासे नाधिगच्छति सिद्धिं प्राप्त तथा यदा ब्रह्म तदाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो धृतात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषो युधश्च च विविक्त सेविलवासी यत वाक्काय मानसा ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः विमुच्य अहङ्कारं बलं दर्पं कामक्रोधपरिग्रहं विमुच्य निर्ममं शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मदभक्तिं लभते परां भक्त्या मामभिजानाति यावान् यच्छामि तत्त्वता ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्मण्यापि सदा कुर्वन् नो मदव्याप्याश्रयाः मतप्रसादादवाप्नोति शाश्वतं मदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परा बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्ता सर्वदुर्गाणि मतप्रसादात् तरिष्यति अथ च त्वमहङ्कारान् न श्रोतसे विनङ्गष्यसि यदहङ्कारमाश्रित्य नो यस्य इति मन्यसे मिथ्येष व्यवसायस्ते प्रकृति स त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धः स्वेन कर्मणा कर्तुं नेच्छियनमोहात् करिष्यस्य विशोऽपि तत् ईश्वरः सर्वभूतानां हृदेशि अर्जुन तिष्ठति भ्रामयेन सर्वभूतानि यत्र रूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत ततः प्रसादात् परां शान्ति स्थापं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यतरं मया विमृश्य तदशेषेण यदच्छसि तथा कुरु सर्वगुह्यतमं भूय शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यासि मे ते इदम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि से
सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज। अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचा। इदं ते न तपस्काय न भक्ताय कदाचन, न चाश्रुशनवे वाच्यं न च मां योऽभ्यसूयति। य इमं परमं गुह्यं मदभक्तैस्विविधास्यति। भक्तिं मयि परां कृत्वा मामे वैसस्य संशया। न च तस्मान् मनुष्येषु किञ्चिन्मे परं कृतं, भविता न च मे तस्मादन्य प्रियतरो भुवि। अद्वेषयसि च य इमं धर्म्यं संवादमावयो, ज्ञानयत्नेन ते निआह मिष्टाः शामिति मे मतिः। श्रद्धवाननसूयश्च शृणुयादपि यो नराः, सोऽपि मुक्तः शुभाल्लोकान् प्राप्नुयात् पुण्यकर्मणाम्। कच्चिदेतं च श्रुतं पार्थ त्वयैकाग्रेण चेतसः, कच्चिज्ञानसम्मोहः प्रनष्टः ते धनञ्जय। अर्जुन उवाच नष्टमोहः स्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत। स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव। सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मना संवादमिमम श्रोष मदभूतं रोमहर्षणं। व्यासप्रसादच्च श्रुत्वा नेतत् गुह्यं मम परं। योगं योगेश्वरात् कृष्णात् साक्षात् कथयता स्वयं। राजन् संवृत्य संवादमिममद्भुतं। केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः। तच्च संस्मृत्य रूपं मत्यद्भुतं हरे। विस्मयोमि महान् राजन् हृष्यामि च पुनः पुनः। यत्र योगेश्वरः कृष्ण यत्र पार्थो धनुर्धरः, तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। ध्रुवा नीतिर्मतिर्मम। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः, तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। श्रीकृष्णार्पणमस्तु। शुभं भवतु, शुभं भवतु। श्रीमद्भगवद्गीता चक्रीय पारायण 1 ते 18 अध्याय आपण केले. जर समजा यदाकदाचित बालकांकडनं चूक झाली असेल तर चुकभूल माफ करणे, चुकभूल माफ करणे, चुकभूल माफ करणे. नमस्कार.